Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will be chanting Kunti Stuti. Kunti's spontaneous glorification of Lord Krishna and her description of the spiritual path are immortalized in Mahabharata and the Bhagavad Puran, that is Srimad Bhagavatam, and they have been recited, chanted and sung by sages and philosophers for thousands of years. Kunti uvacha नमस्ये पुरुषं त्वाद्य मीश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानां मन्तर्बहिरवस्थितम् मायाजवनिकाचन्नम् अज्ञादोषजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तदा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये यथा ऋषिकेशकलेन देवकी कंसेन रुद्धाति चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विशान्महाग्ने पुरुषाददर्शना दसत्सभाया वनवासकृच्छ्रतः मृदे मृदेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विपदः सन्तु तासस्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यस्यात् पुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिरेदमानमधः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्तगुणरुत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमीशान मनाधीनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चित् भगवं चिकीर्षितं तवेहमानस्य ऋणां विडम्बनं न यस्य कश्चिद्दयितोऽस्ति कर्हिचित् त्वेष्यश्च यस्मिन् विषमा मतेरुणाम् जन्म कर्म च विश्वात्मन् न जस्याकर्तुरात्मनः त्रियङ् यादसु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसिदामतावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षं वक्त्रं निनीय भयभावनया स्थितस्य
सा मां विमोहयति भीरपि यद्बिभेति केचित् आहु अजं जातं पुण्यश्लोकस्य कीर्तये यदो प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितो भयात् अजस्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो ददौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्तितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णसः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्यनस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् परायणं राजसुयोजितां हसाम् केवयं नामरूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकानाम् इवेशितुः नेयं शोभिष्यते तत्र यतेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदा सुहृद्दाः सुपक्वौषधिवीरुदः वनाद्रिनद्युदन्वन्तो हेदन्ते तव वीक्षितैः अथ विश्वेशविश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशम् इमं चिन्ति दृढं पाण्डुषु वृष्णिषु त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिम् उद्वहता तद्धा गङ्गे औगमुदन्वती श्रीकृष्ण कृष्ण सकरुष्णयुषभावनेदृ ग्राजन्यवंसदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिलगुरो भगवन्नमस्ते इति कुन्तीकृता श्रीकृष्णस्तुति समाप्ता यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama
Rama Rama Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.